अभूत्? पतितं। बहु उत्तमम् अभूत्। किमर्थं क्षेपणक्रीडा क्रीडामि? विक्रमकरं त्रीणि गदानि अपि तत्र द्वयं गदा देवालयस्य राघवेन्द्रदेवालयस्य बैक् यार्ड् मध्ये किल भगिनि तत्र गतम् एषा क्षिप्तवान् विक्रमस्य गदा अत्र एव प्लेग्रौण्ड् मध्ये एव आसीत् भगिनि सः एव क्षिप्तवान् मिलित्वा क्षिप्तवान् अतः द्वयं गदा तत्र गतं यस्य गदा गदा क्षेपणार्थम् अस्ति वा? भगिनी अहं यदा क्रीडाङ्गणम् आगतवती तदा आरभ्य गदाक्षेपणक्रीडां क्रीडन्तः सन्ति भगिनी मम क्रीडाङ्गणम् आगमनानन्तरं गदाक्षेपणार्थमस्ति वा? पुनः अत एव भगिनी अहं दृष्टवती एवम् उपरि पश्यन्ती आसं भगिनी तदा एकस्य गदा तत्र भगिनी एते द्वौ अपि श्रीधरमपि पृष्टवन्तः किन्तु सः न शक्तवान् इति उक्तवान् केचिकमत् महोदयमेव पृच्छन्तु इति उक्तवान् सः कामत् महोदय कमपि प्रश्नः नास्ति इदानीं गत्वा विक्रमगृहं गच्छति अन्ये सर्वे भवताम् अम्ब यथा वदति तथा क्रीडाङ्गे क्रीडन्ति किमर्थम् इत्युक्ते भवतः कार्यम् अधिकम् अभूत् तथा पुनः किम् उत्तमकार्यं वा सत्कार्यं गदाक्षेपणं राघवेन्द्रमठे अन्येषां गदामपि क्षिपतु स्वस्य गदामपि क्षिपतु मठं प्रति क्षिपतु भवनस्य उपरि क्षिपतु सर्वत्र क्षिपतु अस्तु वा किं तदेव क्षेपणार्थमस्ति वा इति प्रश्नः क्षेपणार्थमस्ति वा इदानीम् अहं भवन्तं क्षिपामि उपरि इति अर्थस्य किं पतितं तत्र एवं भवति वातायनस्य उपरि सज्जा उपरि अक्षरस्य पाकशाला अस्ति तत्र एकमस्ति किल विद्या तत्र दर्पण एमस्ति किल वातायनं तस्य केवलं मठस्य पृष्ठतः गदा क्षेपणार्थमस्ति मठस्य पृष्ठतः अक्षरे इदानीम् एका गदा तत्र अस्ति किमपि कर्तुं न शक्यते अतः आगतवन्तः महादण्डेन ताडनं ददामि महादण्डेन करणं श्रीधरमपि महादण्डेन करोतु इति सत्यं भगिनि